ॐ श्रीविष्णुशास्त्रनामस्तोत्र शान्ताकारं भुजगसयनं पद्मनाभं सुरेशं विस्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिभिद्यानगम्यं वन्दे विष्णुं भवभयहरम् सर्वलोकैगनाथम् ॐ श्रीपरमात्मने नमः अथ श्रीविष्णुसहस्रनामस्तोत्र यस्य स्मरणमात्रेण जन्मसंसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे नमः समस्तभूतानादिभूताय वोवृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे वयसम्पायनुवाच श्रुत्वा धर्मानशेषेण पावनानि च सर्वसः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभासत युधिष्ठिरौवाच किमेकं दैवतं लोके किं व्याप्येकं परायणम् स्तुवन्तः कं कमर्चन्ता प्राप्नुयुर्मानवः शुभं को धर्मः सर्वधर्माणां भवता परमो मता किं जपन्मुच्यते जन्तुर्जन्मसंसारवन्दनाद्भीष्म उवाच जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमं सहस्रेण पुरुषा सततोत्थिता तमेव चार्चयन् नित्यं भक्त्या पुरुषमव्ययम् ध्यायन् स्त्वन्मस्य यजमानस्त्वमेव च अनादिनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्ष्यं स्तवन् नित्यं सर्वदुःखाधिको भवेत् ब्राह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतवोद्भवम् एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवैर्चेन्नरः सदा परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणं पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां यो पिता

ओ विस्णुुर्वटकारो भूतभव्यभवत्भु भूतकृत भूतभज भूतात्मा भूत पवन भूतात्मा च मुक्ता नाम परमा पुरसा साक्षी क्षेत्र गोक्षरव योगो योग विदा प्रधान पुरुषेश्वरः नारसिंहवपु श्रीमान् केशवापुरुषोत्तमः सर्वशर्वशिवस्ताणुर्भूतादीनिधिरव्यय संभवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयम्भूशम्भुरादित्यः पुष्पराक्षो महास्वनः अनादिनिदनो धाता विधाता धातुरुत्तमः अप्रमेयोर्षिकेशः पद्मनाभो विश्वकर्म मनुस्तविष्टस्तविरोद्ध्रुवः आग्राह्य शाश्वत कृष्ण लोहिताक्षप्रतर्दनः प्रपुधश्रीकमुग्दाम पवित्रं मङ्गलं परम् ईशानः प्राणदप्राणो ज्येष्ठः श्रेष्ठ प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः विक्रमी धन्वी मेधावी विक्रम क्रम अनुतमो दुराधर्श कृत कृतिरात्म सुश विस्वरेता प्रजाव अह संबस्वरो व्याल प्रत्यय सर्वर्शन अज सर्वेवर सिद्ध सिद्धि सर्वातिचाकमाग विनसुता वसुर्वसुमनाः सत्यः समात्मा सम्मितः सम अमोघः पुण्डरीकाक्षो वृषकर्मा व्रश वृषाकृतिः रुद्रो बौसिरा बभ्रुर्विश्वयोनिः शुचिस्रवाः अमृत शाश्वतस्थाळुर्वरारोहो महातपाः सर्वगसर्वविद्वानु विश्वक्सेनो जनार्दनः वेदो वेदविद्व्यङ्गो वेदाङ्गो वेदविद् वेद कविः लोकाध सुराध्यो चतुरात्मा चुरात्मा चतुर्दृष्ट चुर्दृष्टचतुर्भुज राजिष्णुर्भोजन भोक्ता सहिष्णुर्जगदादिज अन घोयोजेता पुनर्वसु उपेन्द्रो वान प्राशुरमोक सुचिजि अतीन्द्र संग्रह सर्गो धृता वेद्यो वैद्यः सदा योगी वीरहामाधवो मधुः अतीन्द्रयो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः श्रीमान् मेयात्मा महादृधिक् महेश्वासो महीभर्ता श्रीनिवासः सतां गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिरदमनो हंस सुपर्णो भुजगोत्तमः हिरण्यनाभः सद्भाः पद्मनाभः प्रजापतिः अमृत्यो सर्वदृक्सिंहः सन्दाता सन्धिमान् स्थिरः अजो दुर्मर्षणशास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुत्तमो नाम सत्यः सत्यपराक्रमः निमिषो वाचस्पतिरुदारदिः श्रीमान् न्यायो नेता समीररणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा संवृत्ता सम्प्रमर्दनः अहसंवर्तको वह्निरनिलोदरणीधरः सुप्रसादप्रसन्नात्मा विश्वदृग्विश्वभुगविभुः सत्कर्ता सत्कृता साधुर्जनुर्नारायणो नरः असङ्ख्येयो प्रमेयात्मा विशिष्टाशिष्टिकिच्छुचिः सिद्धार्थसिद्धसङ्कल्पासिद्धिदासिद्धिसादनः वृषायि वृषभो विष्णुर्वृषपरवार्सोदरः वर्धनो वर्धमानश्च विविक्ता श्रुतिसागरः सुभुजो दुर्दरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद् रूपा प्रकाशनः ओजस्ती जो दित्धरा प्रकाशात्मा प्रतापना हरिध्वज पक्षताक्षरों मंत्राः चंद्रांश और भास्कर द्युति ही अमृताशुद्भ ओ भानु सासबिंदु सूर्यश्वरा हाओ सद्धम जगतासेतु सत्यधर्म पराक्रमा हम भोत भव्य भवना था भवना पावनों नला काम कृतकांता कामा काम प्रदा प्रभु युगादिकृयुगावर्तो नैकमायोमासनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्दजित् इष्टो विशिष्टः शिष्टेष्टः शिखण्डीनहुसो वृषः क्रोधः क्रोधकृतकर्ता विश्वबाहुर्महीधरः अच्युत प्रथितः प्राणः प्राणदो वासवानुजः अपां प्रतिष्ठितः स्कन्धः स्कन्धधरोधुर्यो वरदो वायुवाहनः वासुदेवो बृहद् भानुरादिदेवः पुरन्दरः अशोकस्तारणस्तारः शूरः सौरीजनीश्वरः अनुकूलः सतावर्तः पद्मीपद्मनिवीक्षणः पद्मनाभोरविन्दाक्षः पद्मगर्भः शरीरभृत् महृद्धिरुद्धो वृद्धात्मा माहक्षोगरुणध्वजः अतुला भी सर्वो भीमः समयोग्यो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवांसमितिञ्जयः वृक्षरोहितो मार्गो हेतुर्दामोदरः सः महीधरो महाभागो वेगवानमिताशनः उद्भवा देवः श्रीगर्वपरमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः स्थानदो ध्रुवः परर्धि परमस्पष्टः पुष्ट सुवीक्षणः रामो विरामो विरजो मार्गो नयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठपुरुषप्राणः प्राणदः प्रणवप्रथुः हिरण्यगर्वः शत्रोघ्नो व्याप्तो वायुरधोक्षजः परिग्रह उग्रा उग्रसंवस्वरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थाणुः प्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्विर्णस्तविष्टो भूधर्मयोपो महामखः नक्षत्रनेमिर्नक्षत्रे क्षमः क्षाम समीहनः यज्ञो महीज्ञश्च क्रतुः सत्रं सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमं सुवृता सुमुखसूक्ष्म सुगोसा सुखदः सुहृद् मनोहरोजितक्रोधो वीरबाहुर्विदारणः स्वापन स्ववसो व्यापी नैकात्मा नैककर्मकृत वत्सरो वत्सलो वत्सी रगर्भोधनेश्वरः धर्मदुगुब्धर्मकृद्धर्मे सदसदक्षरमक्षरम् अभिज्ञाता सहस्रांशुर्विदाता कृतलक्षणः गभीस्तिनेमि सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्य पुरातनः शरीरभूतभृतभोक्ता भुत भुत कपीन्द्रो भूरिदक्षिणः सोमपोमृतपसोमा पुरोजितपुरुषत्तमः विनयोजय सत्यसन्धो दासार्हसत्त्वतां पतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्भो अम्भोनिधिरन्तात्मा महोदधिशयोऽन्तकः अजो महारः स्वाभाव्यो जितामित्रः प्रमोदनः आनन्दो नन्दनोनन्दः सत्यधर्मा त्रिविक्रमः महर्षिकपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदश्रीदशाधक्ष्यो महाशृङ्गकृतान्तकृतमाहावराहो गोविन्दः सुसेणः कनगाङ्गदी गुह्यो गवीरो गहनो गुप्तश्चक्रगदाधरः वेदाः स्वाङ्गोजितः कृष्णो दृढः शङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्पराक्षो महामनाः भगवान् हलायुधः आदित्यो ज्योतिरादित्यसहिष्णुरगतिसत्तमः सुधन्वाखण्डपरशुरदारुणो द्रविणप्रदः दिविस्पृक्सर्वदिव्यासो वाचस्पतिरयो निजः त्रिसामासामगसामनिर्वाणम्बीजसम्भिषक संन्यासकृच्छमाशान्तो निष्ठा शान्तिः परायणं सुवाङ्गशान्तिदः सृष्टाकुमुदकुवलिशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिर्वृत्तिनवृत्तात्मा संक्षिप्ताक्षेमकिच्छिवः श्रीवासा, श्रीपति श्रीमता श्रीधर श्रीश श्रीनिवास श्रीनिधिश्रीवाबन श्रीधर श्रीकश्रेय श्रीम्ल्लोकत्रश्रय स्वक्ष सतानंद नीर्ज्योतिर्गणशर विजिदत्मा विधेयात्मा सत्कर्तिश्चि संशय उदीर्ण शर्वतक्षुरनी शाश्वत स्थि भूषयो भूषणो शोकनाशनः शोकनासनः कुम्भो शुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रतिरतः प्रद्युम्नोमितविक्रमः कालिनेमिनिहावीरः सौरीसूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः हरिः कामदेवः कामपालः कामी कामीकान्तः कृतागमः अनिर्देश्य वपुर्विष्णुर्विरोनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृतब्रह्म ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मे ब्रह्मज्ञो ब्राह्मणप्रियः महाकर्मो महाकर्म महातीजामहोरगः महाकर्तुर्महायज्ञा महायज्ञो महाहविः स्तव्यः स्तौ प्रिय स्तोत्रं स्तुतिः स्तोतारणप्रियः पूर्णः पूरयिता पुण्यपुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहविः सद्गतिः सत्कृतिः सद सत्ता सद्भूतिः सत्परायणः सूरसेनो यदुश्रेष्ठ संनिवासुयामुनः भूता वासो वासुदेव सर्वासुनिलयो नलः दर्पः दर्पदो दृप्तो दुर्धरोथा पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिर्मूर्तिमान् अनेकमूर्तिरव्यक्तः सत्मूर्तिः सताननः एको नैकः सवः कः किं यत्तत्पदमनुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी वीरहाविषमाशून्यो अमानीमानदो मान्यो लोकस्वामी त्रिलोकधृतसुमेधामेधजोधन्यसत्यमेधाधराधरः तेजोवृषो दुधर सर्वशस्त्रभृताम्बरः प्रग्रह्यो निग्रहो व्यग्रो नयकसिंहौ गदाग्रजः चुर्मूर्तिर्बाश्चुर््यूहति चुरात्मा चुर्भा कपा सवर्त निवृत्तात्मा दुर्जयो दुरीति क्रम दुर्लभो दुर्गमो दुर्गो दुरावासो दुरि शुभांगो लोकसारंग इंद्रकर्मा महाकर्मा कृतकर्मा कृतागम महा। उद्भव सुन्दर सुन्दर रत्ननाभः सुलोचनः अर्को वाचसना शृङ्गि जयन्त सर्वविजयी सुवर्णबिन्दुरक्षोभ्य सर्ववागीवरीश्वरः महारदो महागरतो महाभूतो महानिधिः कुमुदकुन्दर कुन्दः पर्जन्यपावनो नीलः अमृतासोमृतवपुः सर्वज्ञ सुलाभ सुव्रता सिद्धा छत्रुज्य छत्रुतापनह नयोग्रोदुम्बरो स्वस्थस चाळू रांघ निशूडनह सहस्रार्ची सप्तजिवा सप्तेदा सप्तवाहन अमूर्ती रणगोचिंत्यो भयकृतभयनासनह अणुरु बृहत्प्रशासूलो गुणनिर्भिन्निर्गुणो महान् अदृत स्वदृत स्वास्य प्रागवंशो वंशवर्धनः भारभृत्कथितो योगी योगीश सर्वकामदः आश्रमश्रमणक्षाम सुपर्णो वायुवाहन धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः अपराजित सर्वसहो नियन्ता नियमो यमः सत्त्वान् सत्यधर्मपरायणः सत्या सत्य अभिप्राय प्रिहार्योरा प्रिप्रीतिवर्धन विहाय सकतीज्योतिचि भुग विभु रोचना सूर्य सविता रविलोचन अनोहुत भुगभोक्ता सुखदो नैकजोग्रज असदर्षि सनातन सनात्सनातनतम कपिल कपिरप्यय स्वस्तिदा स्वस्ति कृतस्वस्ति स्वस्ति भुक् स्वस्ति, स्वस्ति दक्षिणः अरौत्र कुण्डलीचक्रीविक्रमीर्जितशासनः शिशिरा शब्दशः शिशिरसर्वरीकरः अक्रूरापेसलो दक्षो दक्षिणा क्षविळाम्बरः विद्युत्तमो वीतभया पुण्ड्यश्रवणकीर्तिनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः सन्तो जीवनः पर्यवस्थितः अनन्तरूपोऽनन्तश्रीर्जितमन्युर्भयापः चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्वो लक्ष्मीः सुवीरो रुचिराङ्गदः जननो जनजनमादर भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पहासप्रजागरः ऊर्दुग सत्त्वथाचारः प्राणदप्रणवप्रणः प्रमाणं प्राणनिलयः प्राणभृत्प्राणजीविनः तत्त्वं तत्त्वविदेकात्मा जन्ममृत्युजरातिगः भूर्भुवः स्वस्तरुस्तारः सविता प्रपितामह यज्ञो यज्ञपतिर्यज्ञवा यज्ञाङ्गो यज्ञवाहनः यज्ञभृद्यज्ञकृद्यज्ञभोगि यज्ञसादनः यज्ञान्तकृगुह्यमन्नान्नाद एव च आत्मयोनिः स्वयं जातो वैखानसामगायनः देवकीनन्दनसृष्टास्तीक्षापापनाशनः शङ्खबृन्दकी चक्रेसारं धनुवा गदाधरः रथाङ्गपाणिरक्षोभ्य सर्वप्रेरणायुध सर्वप्रेरणायुध ॐ नम इति इदीदं कीर्तिनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्याना मशेषेण प्रकीर्तितं य इदं शृणुया नित्यं यश्चापि परिकीर्तयेत् नाशुभं प्राप्नुयत् किञ्चित् सौमुत्रेह च मानवः वेदाङ्गो ब्राह्मणस्य क्षत्रियो विजयी भवेत् वैश्योदरसमृद्ध क्षूद्रः सुखममाप्नुयात् धर्मार्थी प्राप्नुयात् धर्ममथार्थी चार्थमाप्नुयात् कामान् प्राप्नुयात् कामीपजार्थी प्राप्नुयात् प्रजां भक्तिमान्यसदोत्थाय शुचिस्तद्गतमानसः सह, सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् यश प्राप्नोति विपुलं ज्ञाति प्राधान्यमेव च अचलां श्रियमाप्नोति श्रेय प्राप्नोत्यमुत्तमम् न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति भवत्य रोगो द्वितिवान् बलरूपगुणान्वितः रोगार्थोमुच्यते रोगात् बद्धोमुच्येद् बन्धनात् भयान्मुच्येद् भीतस्तुमुच्येदापन्नापदः दुर्गाण्यतितरत्यासु पुरुषपुरुषोत्तमं पिस्त्वन्नामसहस्रेण नित्यं भक्तिसमन्वितः वासुदेवाश्रयो मृत्यो वासुदेवपरायण सर्व विशुद्धात्मा ब्रह्म सनातनम मसुबं विद्यते क्वचि जन्म मृत्यु जरा व्याधे भयम श्रद्धा भक्ति समन्वितः युज्येताम शुक्रीधर्तिमृतिकीर्ति न क्रोधो न चात्सर्य न लोभो न सुभामतितपुन भक्ता पुरशोत्तम दोसचंद्रारक नक्षत्रा सौभुर्महो दधि वासुदेव वासुदेवस्य वीरेण विद्रितानि महात्मनः ससुरासुर गं क्षयक्षोर गाराक्षसम वर्तते वर्ततेद कृष्ण से सचराचर इंद्रिया मनोबुद्धि सत्म तेजो बलम धृति वासुदेवाम काहो क्षेत्रम क्षेत्र प्रथम परिकल्पते आचार प्रभव धर्म धर्म सेभुृच्यषया पितरो दैवा महाभूता जंगमा जंगम चेद जगन्नाणो धव योगो ज्ञानम तथा सांख्यम विद्या शिल्पादिकर्म च वेद शास्त्र विज्ञान में जनादना एको विष्णुर्मेदूत पृथक भूतानेकसोक्यान्वा भूतात्मा भुंक्ति विश्वभुगव्यय इमं स्तवं भगवतो विष्णोर्व्यासेन कीर्तितं पठेदिच्छेत् पुरुषः श्रेयः प्राप्तुं सुखानि च विश्वेश्वरमजं देवं जगतः प्रवराप्ययं भजन्ति ये पुष्पराक्षं न तयान्ति पराभवम् ॐ श्रीमहाभारते सत्सहस्त्रायाम् संगीतायां वैयासिक्यासनिके पर्व भीस्मेदिष्टि संवाद श्री प्रसन्नो भगवान्ष्णुर्ियतासन्नो